अथातः कल्पनासिद्धिं व्याख्यास्यामः इति स्माः भगवान् आत्रेयः। का कल्पना पंचसु कर्मसु उक्ता क्रमश्च कः किं च कृत कृतेषु लिंगम तथैव अतिकृतेषु संख्या का किं गुणः केषु च कश्च वस्तिः किं वर्जनीयं प्रतिकर्म काले कृते कियान् वा परिहार कालः प्रणीयमानश्च न याति केनैति शीघ्रं शुचिराच्च वस्तिः साध्या गदाः स्वयि समनैश्च केचित् अस्मात् प्रयुक्तैर्न समं व्रजन्ति प्रचोदितः शिष्यवरेण सम्यगिति अग्निवेशेन विशग्वरिष्ठः पुनर्वसुस्तन्त्रविद् आह तस्मै सर्वप्रजानां हितकाम्यय इदम्। त्रह्यावरं सप्तदिनं परं तु स्निग्धो नरः स्वदयितव्य उक्तः न अतः परं स्नेहनम् आदिशन्ति सात्मी भवेत् सप्तदिनात् परं तु। स्नेहो अनिलं हन्ति मृदु करोति देहं मलानां विनिहन्ति संगम्। स्निग्धस्य सूक्ष्मेषु अयनेषु लीनं स्वेदस्तु दोषं नयति द्रवत्वम्। ग्राम्य औदकानुपरसैः समांसैः उत्क्लेशनीयः पयसा च वम्यः रसैस्तथा जाङ्गलजैः सयूसैः स्निग्धैः कफवृद्धिकरैर्विरेच्यः। श्लेष्म उत्तरश्छर्दयति हि अदुःखं विरेच्यते मन्दकफस्तु सम्यक् अधः कफे अल्पे वमनं विरेचयेद् विरेचनं वृद्धकफे तथोर्ध्वम्। स्निग्धाय देयं वमनं यथोक्तं बान्तस्य पेयादिरनुक्रमश्च स्निग्धस्य सुषुम्नतनोर् यथावद् विरेचनं योग्यतमं प्रयोज्यम्। पेयां विलेपिम् अकृतं कृतं च यूषं रसं त्रिद्विरथैकैश्च क्रमेण सेवेत विशुद्धकायः प्रधानमध्य अवरशुद्धिशुद्धः। यथा अणुरग्निस्त्रीण गोमयाद्यैः सन्दुक्ष्यमाणो भवति क्रमेण महान् स्थिरः सर्वपचस्तथैव शुद्धस्य पेयादिभिरन्तरग्निः। जघन्ये मध्ये प्रवरे तु वेगाश्चत्वार इष्टा वमने षडष्टौ दशैव ते द्वित्रिगुणा विरेके प्रस्थस्तथा द्वित्रिचतुर्गुणश्च पित्तान्तम् इष्टं वमनं विरेकादर्धं कफान्तं च विरेकम् आहुः द्वित्रान् सबिट्कान् अपनीय वेगान्मेयं विरेके वमने तु पीतम्। क्रमात् कफः पित्तम् अथ अनिलश्च यस्य इति सम्यक् वमितः स इष्टः हृत्पार्श्वमूर्ध इन्द्रियमार्गशुद्धौ तथा लघुत्वे अपि च लक्ष्यमाणे। दुश्छर्दिते स्फोटक कोठकण्डु हृत्क विशुद्धिर्गुरुगात्रतां च तृणमोहमूर्छानिलकोप निद्राबलादिहानिर्वमने अति च स्यात्। स्रोतो विशुद्धि इन्द्रिय संप्रसादो लघुत्वम् ऊर्जो अग्निरनामयत्वं प्राप्तिश्च विट्पित्त कफानिलानां सम्यक् विरिक्तस्य भवेत् क्रमेण। स्याच्छ्लेष्म पित्त अनिल संप्रकोपः साधस्तथा अग्निर्गुरुता प्रतिस्या तन्द्रा तथा छर्दिररोचकश्च वातानुलोम्यं न च दुर्विरिक्ते। कफस्र पित्त क्षयज अनिल उत्थाः सुप्ति अंगमर्द क्लम वेपनाद्याः निद्रा बलाभाव तमः प्रवेशाः सौन्मादहिकाश्च विरेचिते अति। संसृष्ट भक्तं नवमे अह्नि सर्पिस्तं पाययत् अपि अनुवासयद् वा तैलाक्तगात्राय ततो निरूहं दद्यात्र ह्यात् न अति बुभुक्षिताय प्रत्यागते धन्वरसेन भोज्यः समीक्ष्य वा दोषबलं यथा अर्हं नरस्ततो निशि अनुवासनार्हो न अतिशीतः स्यादनुवासनीयः। शीते वसन्ते च दिवा अनुवास्यो रात्रौ शरद् ग्रीष्म घनागमेषु
तानेव दोषान् परिरक्षता ये स्नेहस्य पाने परिकीर्तिताः प्राक्। प्रत्यागते च अपि अनुवासनीये दिवा प्रदेयं व्युषिताय भोज्यं सायं च भोज्यं परतो दहे वा त्रहे अनुवास्य अहनि पञ्चमे वा त्रहे त्रहे वापि यथ पञ्चमे वा दद्यात् निरुहात् अनुवासनं च। एकं तथा त्रीन् कफजे विकारे पित्तात्मके पञ्च तु सप्त वा अपि वाते नव एकादश वा पुनर्वा बस्तिन् अयुग्मान् कुशलो विदद्यात्। नरो विरिक्तस्तु निरुहदानं विवर्जयेत् सप्तदिनानि अवश्यं शुद्धो निरुहेण विरेचनं च तद् हि अस्य शून्यं विकसेत् शरीरम्। बस्तिर्वयः स्थापयिता सुखायुर्बलाग्निमेधा शोरवर्णकृच्च सर्वार्थकारी शिशुवृद्धयूनां निरत्ययः सर्वगदापहश्च विश्लेष्मपित्त अनिलमूत्रकर्षि दार्ढ्यावः शुक्रबलप्रदश्च विश्वस्थितं दोषचयं निरस्य सर्वान् विकारान् शमयेत् निरुहः। देहे निरुहेण विशुद्धमार्गे संस्नेहनं वर्णबलप्रदं च न तैलदानात् परमस्ति किञ्चित् द्रव्यं विशेषेण समीरणार्थे स्नेहेन रोक्षं लघुतां गुरुत्वाद् औष्ण्याच्च शैत्यं पवनस्य हत्वा तैलं ददाति आशु मनः प्रसादं वीर्यं बलं वर्णं अथाग्निपुष्टिं मूले निषिक्तो हि यथा द्रुमः स्यात् नीलच्छदः कोमलपल्लवाग्र्यः काले महान् पुष्पफलप्रदश्च तथा नरः स्यात् अनुवासनेन। स्तब्धाश्च ये संकुचिताश्च ये अपि ये पंगवो ये अपि च भग्नरुग्णाः येषां च शाखासु चरन्ति वाताः शस्तो विशेषेण हि तेषु वस्तिः आत्मापने विग्रथिते पुरुषे शूले च भक्त अनभिनन्दने च एवं प्रकाराश्च भवन्ति कुक्षौ ये चामयास्तेषु च वस्तिरिष्टः याश्च स्त्रियो वातकृतोपसर्गा गर्भं न गृह्णन्ति निर्विहि समेताः षिडेन्द्रिया ये च नराः कृशाश्च वस्तिः प्रशस्तः परमं च तेषु। उष्णाभिभूतेषु वदन्ति शीतान् शीताभिभूतेषु तथा सुखोष्णान् तत्प्रत्यनीकौषधसम्प्रयुक्तान् सर्वत्र वस्तिन् प्रविभज्य युञ्ज्यात्। न ब्रह्मणि यान् विदधीत वस्तिन् विशोधिनीयेषु गदेषु वैद्यः कुष्ठप्रमेहादेषु मेदुरेषु नरेषु ये चापि विशोधनीयाः। क्षीणचतानां न विशोधनीयात् न शोषिणां नो वृषदुर्बलानां न मूर्छितानां न विशोधितानां येषां च दोषेषु निबद्धम् आयुः। शाखागताः कोष्ठगताश्च रोगा मर्म ऊर्ध्व सर्व अवयव अंगजाश्च ये सन्ति तेषां न हि कश्चित् अन्यो वायोः परं जन्मनि हेतुरस्ति। वीणमूत्रपित्तादि मलाशयानां विक्षेपसङ्घातकरः स यस्मात् तस्य अतिवृद्धस्य समायन अन्यद्वस्तिं विना भेषजमस्ति किञ्चित् तस्मात् चिकित्सार्थमिति ब्रुवन्ति सर्वां चिकित्सामपि वस्तिमेके। नाभिप्रदेशं कटिपार्श्वकुक्षिं गत्वा सकृद्दोषचयं विलोड्य संस्नेह्य कायं सपुरुषदोषः सम्यक् सुखेन इति च यः स वस्तिः। प्रसृष्टवीणमूत्रसमीरणत्वं रुचि अग्निवृद्धि आशय लाघवानि रोगोपशान्तिः प्रकृतिस्तथा च बलं च तत् स्यात् सुनिरूढलिङ्गम्। स्यादृक् शिरोरिद् गुदबस्तिलिङ्गे सोफः प्रतिस्याय विकर्तिके च रिल्लासिका मारुतमूत्रसङ्गः श्वासो न सम्यक् च निरुहिते स्युः। लिङ्गं यद् एव अति विरेचितस्य भवेत् तदेव अति निरुहितस्य। प्रत्येति असक्तं ससकृच्च तैलं रक्तादिबुद्धे इन्द्रिय संप्रसादः स्वप्न अनुवृत्तिर्लघुता बलं च सृष्टाश्च वेगा सु अनुवासिते स्युः। अधः शरीर उदर बाहु पृष्ठ पार्श्वेषु ऋग् रुक्षखरं च गात्रं
ग्रहस्य विण्मूत्र समीरणानाम् असम्यग् एतानि अनुवासितस्य रिल्लासमोह क्लमसादमूर्छा विकर्तिका च अति अनुवासितस्य यस्य इह यामान् अनुवर्तते त्रिनिस्नेहो नरः स्यात् स विशुद्धदेह आशु आगते अन्यस्तु पुनर्विदेयः स्नेहो न संस्नेहयति हि अतिष्ठन् हिंसन्मताः कर्मनुबस्थयो हि कालस्थितो अर्धेन ततश्च योगः सान्वासना द्वादश वै निरुहा प्राक्स्नेह एकः परतश्च पञ्च काले त्रयो अन्ते पुरतस्तथैकः स्नेहा निरुहान्तरिताश्च षट्सु योगे निरुहास्त्रय एव देयाः स्नेहाश्च पञ्चैव परादिमध्यः त्रीन् पञ्च वा आहुश्चतुरो अथ षड् वा वातादिकानाम् अनुवासनीयान् स्नेहान् प्रदाय आशु विषक् विदद्यात् श्रुतो विशुद्धि अर्थम् अतो निरुहान् विशुद्ध देहस्य ततः क्रमेण स्निग्धं तलस्वेदितम् उत्तमाङ्गं विरिचयेत् त्रिद्विरथैकेशो वा बलं समीक्ष्य त्रिविधं मलानाम् उरः शिरो लाघवम् इन्द्रियाच्छ्यं श्रुतो विशुद्धिश्च भवेद् विशुद्धे गलोपलेपः शिरसो गुरुत्वं निष्ठीवनं चापि अथ दुर्विरिक्ते शिरो अक्षि शङ्खश्रवणार्ति तोद वात्यर्थशुद्धे तिमिरं च पश्येत् स्यात्तर्पणं तत्र मृदुद्रवं च स्निग्धस्य तीक्ष्णं तु पुनर्न योगे इति आतुरस्वस्थसुखः प्रयोगो बलायुषोर्वृद्धिकृत आमयग्नः कालस्तु वस्त्यादिषु याति यावांस्तावान् भवेद्विपरिहारकालः अति आसन स्थान वचांसि यानं स्वप्नं दिवा मैथुन वेगरोधान् शीतोपचार आतपशोकरोषां त्यजेत् अकाल अहित भोजनं च बद्धे प्रणीते विषमं च नेत्रे मार्गे तथा हर्षः कफ विद्विबद्धे न याति वस्तिर्न सुखं निरेति दोषावृतो अल्पो यदि वा अल्पवीर्यः प्राप्ते तु वर्चोऽनिल मूत्रवेगे वाते अतिवृद्धे अल्पबले गुदे वा अति उष्ण तीक्ष्णश्च मृदौ च कुष्ठे प्रणीतमात्रः पुनरेति वस्तिः मेदः कफाभ्याम् अनिलो निरुद्धः सुलाङ्गसुप्ति स्वयथुन् करोति स्नेहं तु युञ्जत् न बुधस्तु तस्मै संवर्धयति एव हितान् विकारान् रोगास्तथा अन्ये अपि अवितर्क्यमाणाः परस्परेण अवगृहीतमार्गाः सन्दूषिता धातुभिरेव चन्नैः स्वैर्भेषजैर्नौपशमं व्रजन्ति सर्वं च रोगप्रशमाय कर्म हीनतिमात्रं विपरीतकालं मिथ्य उपचाराच्च न तं विकारं शान्तिं नयेत् पथ्यमपि प्रयुक्तम् प्रश्नान् इमान् द्वादश पञ्चकर्माणि उद्दिश्य सिद्धौ इह कल्पनायां प्रजाहितार्थं भगवान् महार्थान् सम्यक् जगादर्शि वरो अत्रिपुत्रः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते अप्राप्ते दृढबलसम्पूरिते सिद्धिस्थाने कल्पनासिद्धिर्नाम प्रथमो अध्यायः। धन्यवादः।